सर्वेभ्यः अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति नै तत्पुरुषसमासः, नै प्रवृत्तयः इति। तत्र नै समासस्य विषये अस्माभिः दृष्टम्, अनन्तरं कुसमासस्य विषये अपि अस्माभिः दृष्टम्। इदानीं गतिसमासस्य विषये चर्चा जायमाना अस्ति। तत्र प्रादीनां गतिसंज्ञा भवति क्रियायोगे गतिश्च इति सूत्रेण। तादृशप्रादिः यः गतिसंज्ञकः अस्ति तस्य कृदन्तप्रातिपदिकेन सः यः समासः सः समासः गतिसमासः इति सामान्यमस्ति। परन्तु गतिसमासः अन्यत्रापि भवति, न केवलं गतिश्च इति गतिसंज्ञा तु न केवलं गतिश्च इति न भवति, परन्तु अन्यैः सूत्रैः अपि गतिसंज्ञा क्रियते। तेषाम् अध्ययनम् इदानीं जायमानमस्ति। तत्र प्रथममस्ति ऊर्यादिच्वीदाचश्च इति सूत्रम्। ऊर्यादिगणे ये शब्दाः स्वीप्रत्यान्तशब्दः डाच् प्रत्यान्तशब्दः एतेषां गतिसंज्ञा भवति, तादृशशब्दस्य क्रियायोगे कृभु अस् इत्येतैः योगे समासः गतिसमासः भवति इति अस्माभिः दृष्टं पूर्वमेव। इदानीं गतिसंज्ञां कर्तुम् अन्यानि अपि सूत्राणि सन्ति। तत्र अस्ति अनुकरणं चानिति परम् इति सूत्रं गतवर्गे अस्माभिः दृष्टं। डाच् प्रत्ययः कदा भवति इति चेत् अव्यक्तस्य अनुकरणं यदा क्रियते, अपि च प्रथम अर्धभागे द्वित्वं जायते। तत्र प्रथम अर्धभागे अच्वर्णद्वयम् अस्ति चेत् डाच् प्रत्ययः भवति, डाजन्तः शब्दः गतिसंज्ञकः, अतः गतिसमासः भवति। तत्र पटपटाकृत्य चमचमाकृत्य इत्यादयः। इदानीम् अनुकरणं सानिध्यपरम् इति सूत्रं किं वदति इति चेत् अनुकरणवाची शब्दः यः कोऽपि शब्दः अनुकरणवाची शब्दः क्रियायोगे तस्य गतिसंज्ञा भवति, परन्तु अनितिपरं तस्य अनन्तरम् इति शब्दः न भवेत्। तर्हि क्रियायोगे इत्युक्ते अत्रापि कृभु अस् इत्येतैः योगे अनुकरणवाची शब्दस्य गतिसंज्ञा भवति। गतिसमासः अपि भवति। यथा अत्र काट् कृत्य इति एकम् उदाहरणं, स्वत् कृत्य, एवमेव अनुकरणवाची शब्दः कोऽपि किमपि वदति तस्य अनुकरणं ध्वनिः श्रूयते, तस्य अनुकरणं वयं कुर्मः चेत् तदानीम् अनुकरणवाची शब्दः सत्कृत्य काट्कृत्य पट्कृत्य यत्किमपि भवतु, परन्तु तस्य अनन्तरम् इति शब्दः न भवेत् इति अस्ति। तर्हि किमर्थम् इति शब्दस्य उल्लेखः तत्र कृतः अस्ति? अनुकरणवाची शब्दस्य क्रियायोगे एव गतिसंज्ञा भवति। इति शब्दः तु क्रिया नास्ति, तर्हि इति शब्दः परः अस्ति चेत् गतिसंज्ञा न भवति इति किमर्थं वक्तव्यम्? इति शब्दः तु क्रियावाचकः नास्ति। तर्हि तत्र किम् अस्ति इति चेत् वस्तुतः अत्र इति कृत्वा इति एकः समुदायः अस्ति खलु। इति कृत्वा तत्र इति विशेषणम् अस्ति। तर्हि शब्दसमुदायः इति कृत्वा इत्युक्ते एकम् एवं कृत्वा इति अर्थः। तर्हि तत्र समुदायस्य क्रियावाचकत्वं, यतोहि कृ अस्ति खलु, इति कृत्वा इत्यत्र कृ धातुः अस्ति, तर्हि समुदायस्य क्रियावाचकत्वं वर्तते इति कृत्वा इति शब्दस्यापि क्रियावाचकत्वं वर्तते। इदानीं तत्र काट् इति कृत्वा इति यदा भवति, तत्र तु काट् इति शब्दस्य अनुकरणवाची शब्दस्य गतिसंज्ञा न भवति, यतोहि इति परः अस्ति, तत्र क्रियायोगः अपि अस्ति। काट् इति कृत्वा इत्यत्र क्रियायोगः अस्ति। यदि सूत्रे अनितिपरम् इति न उक्तं तदानीं काट् इति कृत्वा इत्यत्र काट् इत्यस्य गतिसंज्ञा स्यात्, परन्तु तथा नास्ति। अत्र गतिसंज्ञा न इष्यते। इति शब्दः परः वर्तते, गतिसंज्ञा न इष्यते इति कृत्वा तत्र समासः अपि न भवति, गतिसंज्ञा अपि न भवति। काट् इति कृत्वा इति व्यस्तप्रयोगः एव। तदनन्तरम् अस्माभिः दृष्टम् आदर अनादरयोः सदसति इति। आदरार्थे सत् शब्दस्य, अनादरार्थे असत् इति शब्दस्य, तयोः क्रियायोगे गतिसंज्ञा भवति। सत् शब्दस्य आदरार्थे क्रियायोगे गतिसंज्ञा, असत् शब्दस्य अनादरार्थे क्रियायोगे गतिसंज्ञा भवति। तर्हि तत्र यथा सत् कृत्वा इत्युक्ते सत्कृत्य
इत्यत्र सत् इत्यस्य गतिसंज्ञा, अतः कृ धातोः योगे कृत्य इति प्रातिपदिकेन सह गतिसमासः, सत्कृत्य असत्कृत्य इति तत्र समासः अस्ति, गतिसमासः। केवलं शब्दद्वयमेव अस्ति, अत्र सूत्रं विशिष्टमस्ति, सत्कृत्य असत्कृत्य इति समस्तपदं प्राप्तम्। तदनन्तरम् इदानीं तत्र भूषणे अलम् इति सूत्रमपि अस्माभिः पठितमासीत्। तत्र भूषणार्थे यः अलम् इति शब्दः, तस्य क्रियायोगे गतिसंज्ञा भवति। अलं शब्दस्य तत्र बहवः अर्थाः सन्ति। प्रतिषेधार्थे अपि भवति, सामर्थ्यार्थे भवति, पर्याप्त्यर्थे, भूषणार्थे इति अनेके अर्थाः सन्ति। अस्मिन् सूत्रे भूषणार्थे, डेकोरेशन्, ऑर्नमेंट इत्यस्मिन् अर्थे भूषणशब्दस्य क्रियायोगे गतिसंज्ञा भवति। तर्हि अलं कृत्वा इति चेत् अलङ्कृत्य इति समस्तपदम्, अलङ्कृत्य इति समस्तपदम्, एकं समस्तपदं प्राप्तुम् अत्र सुतः एकम् इत्युक्ते अलङ्कृत्य अस् धातुः अलं भूय इति अपि भवितुमर्हति इति एवं रीत्या कृ अस् भू अलं भूय इति भवितुमर्हति, परन्तु अलङ्कृत्य इति शब्दः बहु प्रसिद्धः वर्तते। तावत्पर्यन्तम् अस्माभिः प्राप्तम् आसीत् गतवर्गे। भूषणे अलम् इति सूत्रमपि पठितं खलु गतवर्गे? आं भगिनि। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। अन्तर् अपरिग्रहे इति सूत्रं किम्? अनिमा भगिनी पठति वा? आं भगिनि। अन्तरपरिग्रहे अपरिग्रहार्थे विद्यमानस्य अन्तर् इति शब्दस्य गतिसंज्ञा भवति। अन्तःशब्दोपरिग्रहे अर्थे गतिसंज्ञो भवति। परिग्रहः इत्यस्य अर्थः स्वीकरणं, तदाभावे गतिसंज्ञा विधीयते। अन्तर् इति शब्दस्य अर्थः मध्ये अस्वीकरण इति भवति चेत् क्रियायोगे गतिसंज्ञा जायते। निपातसंज्ञा वर्तते इति कारणेन स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा भवति। गतिसंज्ञा जायते इति कृत्वा अस्य कृदन्तेन सह गतिसमासः भवति कुगतिप्रादयः इत्यनेन सूत्रेण। अत्र गतिसमासः नित्यसमासः भवति, अपि च त्वाप्रत्ययस्य स्थाने ल्यबादेशः भवति। न परिग्रहो परिग्रह तस्मिन् अपरिग्रहे अन्तः प्रथमान्त अपरिग्रहे सप्तम्यन्तम् उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः, गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः, प्रागीश्वरान्निपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति। अनुवृत्तिसहितसूत्रम् अन्तरपरिग्रहे क्रियायोगे गतिः निपाताः। तत्र अपरिग्रहार्थे अपि अन्तर्शब्दस्य गतिसंज्ञा भवति इति उक्तमस्ति। अन्तर् इति शब्दस्य अर्थः मध्ये, तत्र अस्वीकरणं किम् अर्थम् अहं न जानामि, परन्तु मध्ये अस्ति इति अर्थः अस्ति अन्तर् इति शब्दस्य। इत्युक्ते अन्तर् इति शब्दस्य अत्र अन्तर् अपरिग्रहे इति उक्तं खलु। परिग्रहः इत्युक्ते स्वीकरणं, परिग्रहः। अपरिग्रहः इत्युक्ते अस्वीकरणम्। अस्वीकरणम् इत्यस्य कः अर्थः अत्र इति चेत् मध्ये इति अर्थः। अत्र स्वीकरणम् इति अर्थः नास्ति, अत्र नै अस्ति खलु। नै इति अस्य अर्थः स्वीकरणम् इति नास्ति, परन्तु अन्यः कोऽपि अर्थः। कः अर्थः अत्र इति चेत् मध्ये इति अर्थः। मध्ये भवति परन्तु तस्य अस्वीकरणं भवति इति अर्थः वा? तस्य अस्वीकरणं भवति इति न अर्थः। अस्वीकरणम् इत्युक्ते स्वीकरणं नास्ति, अन्यत् किमपि स्वीकरणं न भवेत्। अन्तर् इति शब्दस्य अर्थः स्वीकरणम् इति न भवेत्, तर्हि अन्यः कोऽपि अर्थः।
स्वीकरणं नास्ति परन्तु अन्यः कोऽपि अर्थः सः अर्थः अत्र मध्ये अर्थः अत्र तु मध्ये इति अर्थः इति आमाम् अस्तु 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 तस्य तु अस्मिन् सूत्रे तु गतिसंज्ञा अपि भवति अनेन सूत्रेण गतिसंज्ञा अपि भवति निपातसंज्ञा अपि भवति यतोहि सम्पूर्णसूत्रं भवति अन्तरपरिग्रहे क्रियायोगे गतिः निपाताः इति अत्र क्रियायोगे अपि भवेत् इत्यपि अस्ति कृ भुवस् इत्यनेन योगे यदा तस्य प्रयोगः भवति तदा गतिसंज्ञा निपातसंज्ञा एवं भवति इति तत्र नञ् तत्पुरुषः अस्ति न परिग्रहः अपरिग्रहः तस्मिन् अपरिग्रहे इति अस्ति अग्रे पठामि वा न बहु समीचीनं भगिनि धन्यवादः तर्हि सूत्रार्थः स्पष्टः अस्ति इति मन्ये अन्तर् इति शब्दस्य अपरिग्रहार्थे क्रियायोगे गतिसंज्ञा भवति परिग्रह नाम स्वीकरणम् अपरिग्रह नाम स्वीकरणं नास्ति अन्यत् किमपि भवेत् अन्यः इत्युक्ते स्वीकरणभिन्नार्थः स्वीकरणम् इति अर्थः नास्ति परन्तु तस्मात् भिन्नः कश्चन अर्थः भवेत् तत्र अर्थः तु भवेत् अन्तर् इति शब्दस्य अर्थविहीनः शब्दः न अर्थः भवेत् परन्तु स्वीकरणम् इति अर्थः न भवेत् परन्तु अन्यः अर्थः सः अर्थः कः इति चेत् तत्र मध्ये इति अर्थः विवक्षितः अस्ति व्यवधानम् इत्यर्थे व्यवधानम् इन् बिट्वीन् डिस्टेन्स् फ्रम् वन् प्लेस् अन्तर् इति भवति खलु इत्युक्ते तत्र भेदः इत्यर्थे खलु भेदः इति अर्थे अपि भवितुमर्हति अपि च व्यवधानम् इत्युक्ते तादृश अर्थः अत्र तादृश उदाहरणं न दृश्यते परन्तु मध्ये इत्यस्मिन् अर्थे एव प्रयोगः परन्तु अन्ये अर्थे स्वीकरणम् इत्युक्ते स्वीकरणभिन्नः यः कोऽपि अर्थः भवितुमर्हति अतः तादृश उदाहरणं लभ्यते वा इति पश्यामः तावदेव अत्र स्वीकरणम् इति अर्थः नास्ति परन्तु अन्यः अर्थः यथा भवति वदति भेदः छिद्रं व्यवधानं मध्ये इति भिन्नभिन्न अर्थाः सन्ति अत्र तु मध्ये इत्यस्मिन् उदाहरणं दृश्यते अन्येषु अर्थेषु भवति वा इति द्रष्टव्यं किं श्रूयते वा मन्दं श्रूयते महोदय अत्र शब्दकल्पद्वयम् अन्तर्शब्दस्य मध्यं प्रान्तं स्वीकारः इति त्रयः अर्थाः उक्ताः वर्तन्ते तत्र मध्यं प्रान्तम् इत्यस्मिन् अर्थे अपि प्रायः भवितुमर्हति स्वीकारः इति एकः अर्थः अस्ति तद्विना समीचीनम् अस्तु तर्हि अग्रे गच्छामः विजयलक्ष्मी भगिनी पठति वा आं भगिनि अपरिग्रहे इति किमर्थम् उक्तम् श्येनः मूषिकाम् अन्तर्हत्वा गतः अन्तर् इति शब्दस्य परिगृह्य स्वीकरणम् इत्यर्थः वाक्यस्य अर्थः श्येनः मूषिकां परिगृह्य गतः इत्यर्थः गतिसमासः न भवति इति कारणेन ल्यबादेशः अपि न भवति अत्र अपरिग्रहे इति किमर्थम् उक्तम् इत्यस्य उदाहरणमस्ति शेन इत्युक्ते ईगल् शेन मूषिकाम् अन्तर्हत्वा गतः इति वाक्यमस्ति अत्र अन्तर् इति शब्दस्य परिगृह्य इत्युक्ते स्वीकरणम् इति अर्थे उपयोगः दृश्यते अत्र अर्थः भवति
श्येनः मूषिकां परिगृह्य इत्युक्ते स्वीकृत्य गतः इति अर्थः। अत्र स्वीकृत्य इति अर्थः अस्ति इति कृत्वा अत्र गतिसमासः न भवति अन्तर् इति शब्दस्य, अतः ल्यबादेशः अपि न भवति। अन्तर्हत्वा इति एव भवति। अन्तर् हत्वा इत्यस्य ल्यबादेशः भवति चेत् किं भवति भगिनि? हत्य हत्य हत्य। अन्तर्हत्य इति प्रयोगः न भवति। अग्रे पठामि वा? आमां पठतु। मध्ये हत्वा अन्तर्हत्य शरीरस्य मध्यभागे हननं कृत्वा मृतकस्य त्यागः। अन्तर्योगः हत्वा इत्यस्मिन् त्यागः इति अर्थः अस्ति इति कृत्वा इति कारणेन अपरिग्रहार्थः भवति। अस्वीकरणम् इति अर्थः भवति। अस्तु, अतः अन्तर् इति शब्दस्य अन्तर्परिग्रहे अन्तर् अपरिग्रहे इति सूत्रेण गतिसंज्ञा भवति। तादृशस्य गतिसंज्ञकस्य क्त्वा इति कृदन्तेन सह गतिसमासः कुगतिप्रादयः इत्यनेन सूत्रेण भवति। समासे नैपूर्वे क्त्वो ल्यप् इति सूत्रेण त्वा स्थाने ल्यबादेशः भवति। ध्वनिः अस्ति बैक्ग्रौण्ड् मध्ये। अन्तर्योगः हन् योगः ल्यप्। अन्तर् हन् ल्यप् इत्यस्य लोपानन्तरं किं तत् शब्दः किं भगिनि? तत् पदं कस्य लोपः भवति? मनसि न आय। किं किं? लकारस्य अपि च पकारस्य लोपः भवति खलु? कुत्र पश्यति? अन्यत्र वा? यप् इति अत्र वा? तत्र लशको तद्धिते हलन्त्यं न, तत् पदं किं? कस्य लोपः भवति? इत्संज्ञकस्य। इत्संज्ञकस्य। अस्तु, किम्? अनुबन्धम्। अनुबन्धानां लोपानन्तरं मनसि न आयाति एव। अनुबन्धानां लोपानन्तरं य इति अवशिष्यते। अनुदात्त उपदेश वनति तनोति आदीनां आदीनाम् अनुनासिक लोपो झलिक्निति इत्यनेन अनुदात्तोपदेशानाम् अनुनासिकान्तानाम् अङ्गानां वनते स्तन इत्यादीनां च लोपो भवति झलादौ क्निति प्रत्यये परतः। अतः अन्तर्योगः योगः य ह्रस्वस्य पिति कृति तुक् इत्यनेन ह्रस्वस्य तुगागमः भवति। कृत् सम्यके पित् प्रत्यये परे अन्तर्योगः योगः तुक् योगः य अन्तर्हत्य इति प्रातिपदिकं लभ्यते। त्वान्तं कृदन्तं त्वातो सुन् कसुनः इत्यनेन सूत्रेण अव्ययसम्यकं भवति। अतः तस्मात् त्वान्तात् सुबुत्पत्तिः यदा जायते तदा अव्ययात् आप् सुपः इत्यनेन सुप् प्रत्ययस्य लुक् भवति। तर्हि अन्तर्हत्य इति रूपं लभते। अत्र मध्ये हत्वा इति उदाहरणं। मध्ये हत्वा इत्यस्य समासः मध्ये इति अर्थे अन्तर् इत्यस्य प्रयोगः भवति चेत् तत्र समासः भवति। तस्य गतिसंज्ञा भवति, अपि च कुगतिप्रादयः इति सूत्रेण समासः अपि भवति। अत्र अन्तर्हत्य इत्यत्र अर्थः भवति मध्ये हत्वा इति। तत्र शरीरस्य मध्यभागे हननं कृत्वा मृतकस्य त्यागः।
इत्युक्ते किमपि इञ्जुरि स्वीकरणं नास्ति, स्वीकृत्य गतः इति न। अत्र स्वीकरणस्य अर्थः न उपयुज्यते, अत्र तु मध्यभागे इति अर्थः अस्ति। शरीरस्य मध्यभागे यदा कस्यचित् इञ्जुरि कथं वक्तव्यं भगिनि? किमपि किम् शरीरे रोगः, शरीरे किम् इञ्जुरि हिंसा वा? इञ्जुरि इत्युक्ते क्षति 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 शरीरस्य मध्यभागे यदा क्षतिः भवति अपि च कस्यचित् जीवनत्यागः करोति, कस्यचन जनः जीवनत्यागः करोति, तदा अन्तर्हत्वा इति अन्तर् इति पदस्य गतिसंज्ञा भवति, अपि च अन्तर्हत्य इति समासं कृत्वा रूपं लभ्यते। अत्र कानि कानि सूत्राणि सन्ति अत्र वदामि। कुवति प्रादयः इति सूत्रेण समासः भवति, अपि च समासे नैपूर्वे त्वो ल्यप् इत्यनेन त्वा इत्यस्य ल्यबादेशः भवति, अपि च ह्रस्वस्य पितिकृति तुक् इत्यनेन ह्रस्व अच् अस्ति पूर्वम्, अतः तुक् इति आदेशः भवति। तत् यकारस्य पूर्वम् अजाम् अनन्तरं भवति, अपि च अनुदात्तोप तत् किमपि दीर्घं सूत्रमस्ति तत्र तत् किमर्थं भगिनि तत् दीर्घसूत्रं? हन् धातोः तस्मिन् सूत्रे अन्तर्भूतः। हन् धातोः लोपः, हन् धातोः नकारस्य लोपः भवति जलादिति। तत्र हन् धातोः नकारस्य लोपः भवति जलादिकिनिति निति परे, अतः अन्तर्योगः ह योगः य। इदानीं ह्रस्वस्य पितिकृति तुक् इति हकारात् अनन्तरं ह्रस्व अकारः अस्ति, अतः तुक् आगमः भवति। अन्तर्ह त अपि च य इति अन्ततो गत्वा तेषां वर्णमेलनेन अन्तर्हत्य। एकक्षणम्, अत्र वस्तुतः अनुदात्तोपदेशवनति इत्यादीनाम् इति न, तत्र मया दोषेण लिखितमस्ति। तत्र वस्तुतः वाल्यपि इति सूत्रेण, यतोहि य इति यः प्रत्ययः सः प्रत्ययः जलादि नास्ति खलु। य इति जलादि नास्ति, जलादि नास्ति, यद्यपि प्रत्ययः कित् अस्ति, यतोहि त्वा प्रत्ययः कित् अस्ति, अतः कित्वं ल्यप्रत्यये अपि अध्यारोपितम् अस्ति स्थानिवद्भावेन, अतः ल्यप्रत्ययः कित् अस्ति, जलादिः नास्ति, अतः अनुदात्तोपदेशवनतितनत्यादीनाम् इति नास्ति, परन्तु वाल्यपि इति अग्रिमसूत्रमस्ति। वाल्यपि, ल्यपि परतः अपि अनुनासिकस्य लोपः भवति, विकल्पेन भवति। अत्र तु विकल्पेन नास्ति खलु, हन्य इत्यपि भवति वा? इत्युक्ते तत्र मकारान्तानां अत्र पश्यतु, वाल्यपि इति सूत्रे व्यवस्थितविभाषा वर्तते, अतः मकारान्तानाम् एव विकल्पः अस्ति, अन्येषां विकल्पः नास्ति। अस्तु अस्तु, अतः अत्र एकमेव रूपम्। पुनः वदतु भगिनि। वाल्यपि, वाल्यपि इति सूत्रेण नकारस्य लोपः भवति ल्यपि परे, परन्तु अयं व्यवस्थितविभाषा, इत्युक्ते सर्वत्र विकल्पेन भवति इति नास्ति, सर्वत्र विकल्पेन भवति इति नास्ति।
मकारान्तानां विकल्पः भवति, अन्येषां न भवति। अनुनासिकान्त अङ्गम् अस्ति चेत् तत्र नकारान्तः मकारान्तः ञकारान्तः यः कोऽपि भवितुम् अर्हति खलु। तर्हि गम्य गम्य इत्यत्र मकारान्तः अस्ति चेत् तत्र यथा आगत्य आगम्य रूपद्वयमस्ति, परन्तु हन् धातुः अस्ति चेत् आहत्य इत्येव, न तु हन्य। तत्र रूपद्वयं नास्ति, हन् धातोः रूपद्वयं नास्ति, एकमेव रूपम्। अतः त्वातोसुन् कसुनः इत्यनेन ल्यबन्तस्य अव्ययसम्यकं भवति, त्वन्तस्य भवति, अत्र स्थानिवत् अस्ति इति कृत्वा ल्यबन्तस्यापि सम्यकं भवति। अव्ययात् आप्सुपः इत्यनेन सुप् प्रत्ययस्य लोपः भवति, अन्तर्हत्य इति रूपं लभ्यते। कस्मिन् अर्थे? मध्ये इति अर्थे, अन्तर् इत्यस्य मध्ये इति अर्थे। अग्रे पठितुं न शक्यते, भवती स्लैड् करोतु। धन्यवादः भगिनी, बहु समीचीनमस्ति। तर्हि अत्र एकः विशेषः कः इति चेत् अत्र कृबु अस्ति इति नास्ति, कृबस्ति योगे इति नास्ति। अत्र कृबस्ति योगे एतादृश अर्थः त्यागः इत्यर्थः न आयाति, कृबस्ति योगे जननम् इत्यर्थः आयाति। अतः अत्र कृबस्ति योगः इति नास्ति, हन् धातोः योगः एव अस्ति। अत्र तादृश उदाहरणमेव लभ्यते, अन्तर्हत्य इति एकं वक्तव्यम्। अस्तु, कोऽपि प्रश्नः अस्ति वा अत्र? सर्वैः बुद्धं वा? तर्हि अग्रे गच्छामः। कणे मनसि श्रद्धा प्रतिघाते इति सूत्रं वयं पठामः। तर्हि किं शोभा भगिनी पठितुम् इच्छति वा? आं भगिनि, पठामि। कणे घाते, क्षम्यतां, कणे मनसि श्रद्धा प्रतिघाते इति सूत्रम् अस्तु, प्रथमाध्याये एव अस्ति, चतुर्थपादे। कणे शब्दे मनश्शब्दश्च श्रद्धा प्रतिघाते क्रियायोगे गतिसंज्ञौ भवतः। श्रद्धा प्रतिघातः नाम सम्पूर्णरूपेण इच्छा तृप्तिः अथवा अभिलाषनिवृत्तिः, अभिलाषनिवृत्तिः इति। अस्तु, कणे शब्दः सप्तमी प्रतिरूपकः निपातः अभिलाष अतिशये वर्तते। मनश्शब्दः अपि अत्र एव, अत्र मनश्शब्दः अपि तथा एव इति अस्ति वा भगिनि? अत्र एव इति अस्ति वा? अत्र एव इत्युक्ते अस्मिन्नेव अर्थे इति अर्थः। अस्तु, अत्र एव, अर्थात् कणे शब्दः सप्तमी प्रतिरूपकः निपातः अभिलाषायाः अतिशयार्थे इण्टेन्स् डिसैर् प्रयुक्तः अस्ति। एवमेव मनश्शब्दः अव्ययं नास्ति, तथापि अभिलाषायाः अतिशयार्थे प्रयुक्तः अस्ति। इच्छायाः पूर्तिपर्यन्तं श्रद्धा प्रतिघातशब्दस्य प्रयोगः भवति, तदेव अभिलाषायाः अतिशयिता भवति। निपातसंज्ञा वर्तते इति कारणेन स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा भवति। गतिसंज्ञा जायते इति कृत्वा अस्य कृदन्तेन सह गतिसमासः भवति, कुगतिप्रादयः इत्यनेन सूत्रेण। अत्र गतिसमासः नित्यसमासः भवति, अपि च त्वा प्रत्ययस्य स्थाने ल्यबादेशः भवति। सामान्यतया एतेषु सूत्रेषु क्रियायोगः इत्युक्ते कृ भू अस् इत्येतेषां धातूनां योगः स्यात्, किन्तु अस्मिन् सूत्रे क्रियायोगः हन् इति धातोः योगे भवति, यतोहि श्रद्धा प्रतिघातः कृ भू अस् इत्येतैः धातुभिः न भवति। कृ भू अस् इत्येतेषां धातूनाम् अर्थः जननम् इति, किन्तु अस्मिन् सूत्रे तादृशः अर्थः न विवक्षितः।
श्रद्धा प्रतिघातः इति शब्दस्य प्रयोगेण कणे च मनः च तयोः इतरेतरयोगद्वन्द्वः कणे मनसि श्रद्धायाः प्रतिघातः श्रद्धाप्रतिघातः तस्मिन् श्रद्धाप्रतिघाते षष्ठी तत्पुरुषः कणे मनसि प्रथमा द्विवचनान्तं श्रद्धाप्रतिघाते सप्तम्यन्तम् उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः प्राग्रीश्वरान्निपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति। अनुवृत्तिसहितसूत्रं कणे मनसि श्रद्धा प्रतिघाते क्रियायोगे गतिः निपातः। अस्तु, तर्हि तत्र कणे मनसि श्रद्धा प्रतिघाते इति सूत्रम् इत्युक्ते तत्र कणे शब्दः मनस् इति शब्दः इति तयोः श्रद्धा प्रतिघाते क्रियायोगे गतिसंज्ञौ तयोः गतिसंज्ञा भवति। एतेन सूत्रेण कणे इति शब्दः मनस् इति शब्दः तयोः, अपि च श्रद्धा प्रतिघातः इत्युक्ते सम्पूर्णरूपेण इच्छा तृप्तिः इति। अतः तत्र अभिलाषा निवृत्तिः इति। यदा इच्छायाः सम्पूर्ण तृप्तिः भवति, प्राप्तिः भवति, तर्हि तत्र अभिलाषा निवर्तते, अभिलाषा न तिष्ठति। कणे शब्दः सप्तमी प्रतिरूपकः निपातः। अभिलाषा अतिशये वर्तते। अस्तु, कणे इति शब्दः अभिलाषा अतिशये वर्तते, अपि च तत्र सप्तमी प्रतिरूपकः निपातः। तत् न अवगतं भगिनि, सप्तमी प्रतिरूपकः निपातः इति। कणे इति शब्दः सप्तमी विभक्तिः दृश्यते खलु? आम्, सप्तमी प्रतिरूपकः इति तत्र इत्युक्ते अव्ययम् अस्ति चेत् तत्र विभक्तिः न दृश्यते खलु? अव्ययम् अस्ति चेत् अव्ययम् अस्ति, अत्र सप्तम्यन्तम् अस्ति, तथापि तद् अव्ययमेव। सप्तमी विभक्तिः अपि अस्ति, सप्तमी प्रतिरूपकं निपातः अथवा अव्ययम् इत्युक्ते तादृश अव्ययपदानि अपि सन्ति यत्र एतादृशविभक्तिः दृश्यते। तृतीयसप्तम्योर्बहुलम् इति सूत्रेण वा? न न न न, विकल्पेन एतत्तु अव्ययीभावसमासः नास्ति खलु? सत्यम्। अस्तु अस्तु, तर्हि तत्र कणे इति शब्दः सप्तमी अव्ययम् अस्ति चेदपि सप्तमी रूपे स्वीकृतम् अस्ति। अस्तु, निपातः अस्ति। अपि च मनःशब्दः अपि तथा एव, इत्युक्ते तत्रापि अभिलाषा निवृत्तिः इति अर्थे तत्र स्वीकृतम् अस्ति। तर्हि इत्युक्ते अर्थात् तत्र कणे शब्दः सप्तमी प्रतिरूपकः निपातः। अस्तु, अभिलाषायाः अतिशयार्थे इण्टेन्स् डिसैर् प्रयुक्तः अस्ति। अस्तु, अभिलाषायाः अतिशयार्थे अस्तु, कणे शब्दः तदा एव गतिसंज्ञकः भवति। कणे अपि च मनस् इति एवमेव मनःशब्दः अव्ययं नास्ति, तथापि अभिलाषायाः अतिशयार्थे प्रयुक्तः अस्ति। अव्ययं नास्ति मनस् इति शब्दः, विभक्तयः भवन्ति, तथापि अभिलाषायाः अतिशयार्थे प्रयुक्तः अस्ति। इत्युक्ते तत्रापि अतिशयेन इच्छा इति इच्छायाः पूर्तिपर्यन्तं श्रद्धा प्रतिघातशब्दस्य प्रयोगः भवति। अस्तु, तत्र यावत्पर्यन्तम् इच्छा अस्ति तावत्पर्यन्तं श्रद्धा प्रतिघातशब्दस्य प्रयोगः भवति, तदेव अभिलाषायाः अतिशयिता भवति। अस्तु, इत्युक्ते तदेव इत्युक्ते तत्र श्रद्धा प्रतिघातशब्दस्य प्रयोगः अभिलाषायाः अतिशयिता भवति इति
भवति इति चिन्तयामि तत्र भगिनि। निपातसंज्ञा वर्तते इति कारणेन तत्र स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा अपि भवति। अपि च गतिसंज्ञा जायते इति कारणेन तत्र कृदन्तेन सह गतिसमासः भवति कुगतिप्रादयः इत्यनेन सूत्रेण। अत्र गतिसमासः नित्यसमासः भवति। अपि च त्वा प्रत्ययस्य स्थाने लबादेशः भवति। तत्र एकं सूत्रम् अस्ति, त्वा किम् अस्तु इदानीं द्रष्टव्यं। त्वा प्रत्ययस्य स्थाने यदा लेप् आदेशः भवति, सामान्यतया एतेषु सूत्रेषु क्रियायोगः इत्युक्ते अस्तु तत्र इदानीं पर्यन्तं पठितवन्तः तत् यत् कृ भू अस् योगे एव एते समासाः भवन्ति कृदन्तेन सह इति। किन्तु तत्र कृ भू अस् इत्येतैः धातुभिः न भवति, यतोहि तेषां धातूनाम् अर्थः जननम् इति, किन्तु अस्मिन् सूत्रे तादृशः अर्थः न विवक्षितः। कृ भू अस् इति जननम् इति इत्युक्ते तत्र एक्सिस्टेन्स् इति भू अस् इत्यनयोः अर्थः अस्ति। कृ इत्यस्य अर्थः करोति जननम् इति अस्ति वा भगिनि? तस्य अपि अर्थः कृ भू अस् इति त्रयाणामपि जननम् इत्यर्थे एव प्रयुक्तः अस्ति एतेषु सूत्रेषु। करोति इति यदा वयं वदामि, करोति इत्युक्ते तत्र किमपि क्रियते येन अन्यत् किमपि जायते खलु। सत्यं, यत् पूर्वं न स्वीकृत्य अहं घटं करोमि, सत्यं जननम् इति अस्ति। अस्भू धातोः जननम् इति अर्थः नास्ति, अस्तित्वम् इति अर्थः अस्ति, परन्तु अत्र कृ धातोः सहयोगः वर्तते इति कृत्वा अस्भू इत्ययोः अपि जननम् इत्यर्थः। अस्तु, जननमिति, किन्तु अस्मिन् अर्थे अस्मिन् सूत्रे तादृश अर्थः न विवक्षितः। यतोहि श्रद्धा प्रतिघातः इति शब्दस्य प्रयोगेण तत्र श्रद्धा प्रतिघातः इति इत्यस्य अर्थः किम् आसीत्? किं सम्पूर्णरूपेण इच्छा तृप्तिः इति तादृश अर्थः तत्र न भवति यदि कृ भू अस् इति आगच्छति, यतोहि तत्र जननम् इति अर्थः भवति। अतः तयोः योजनं न भवति अस्यां प्रक्रियायां। कणे च मनः च इति तत्र अस्तु, कणे मनसि इति द्वन्द्वसमासः दृश्यते। अपि च श्रद्धायाः प्रतिघातः इति तत्र षष्ठीतत्पुरुषः। कणे मनसि अस्तु, प्रथमा द्विवचनान्तं श्रद्धा प्रतिघाते सप्तम्यन्तम् इति। उपसर्गाः क्रियायोगे इति सूत्र इत्यस्मात् सूत्रात् तत्र क्रियायोगे इति स्वीकृतम् अनुवृत्तिः। गतिश्च इत्यनेन गतिः इति अनुवृत्तिः स्वीकृतं। प्राग्रीश्वरान् निपाताः इत्यस्य अधिकारः वर्तते। तेन कारणेन गतिसंज्ञा निपातसंज्ञा इति समुच्चयः भवति। अनुवृत्तिसहितसूत्रे कणे मनसि तत्र द्विवचनं प्रथमविभक्ति द्विवचनं श्रद्धा प्रतिघाते क्रियायोगे गतिः निपातः च भवति इति। कणे मनसि श्रद्धा प्रति इत्युक्ते कणे शब्दस्य मनःशब्दस्य श्रद्धा प्रतिघाते इत्युक्ते तत्र इच्छापूर्तिः यदा भवति, इच्छापूर्त्यां क्रियायोगे गतिः अपि निपातः संज्ञौ भवतः इति अनुवृत्तिसहितसूत्रार्थः भवति। तावत् अस्ति भगिनि, सम्यक् वा? आमाम्, कणे मनसि श्रद्धा प्रतिघाते इत्युक्ते अत्र शब्दद्वयं वर्तते। कणे इति एकः शब्दः, मनः इति एकः शब्दः, तयोः श्रद्धा प्रतिघातार्थे
इत्युक्ते तीव्ररीत्या इच्छायाः पूर्तिः, तस्मिन् अर्थे अनयोः शब्दयोः क्रियायोगे गतिसंज्ञा भवति। कणे इति शब्दः अव्ययमस्ति, परन्तु सप्तमी विभक्तिः तत्र दृश्यते, यद्यपि अव्ययमस्ति। मनः इति शब्दः तु अव्ययं नास्ति, परन्तु तथापि तत्र अभिलाषायाः तीव्ररीत्या अतिशयार्थे पूर्तिः वर्तते इति कृत्वा, अतिशयार्थे पूर्तिः वर्तते चेत् तदानीं तस्यापि क्रियायोगे गतिसंज्ञा भवति। अस्तु, अरुणा भगिनी, तत्र प्रथमद्विवचनान्तं वा द्वितीयद्विवचनान्तं वा? कुत्र? कणे मनसि प्रथमा एव, प्रथमा। अस्तु अस्तु, तर्हि किं भगिनी, तत्र एकं वाक्यम् अग्रे अस्ति वा? वाक्यम् उदाहरणरूपेण अस्य? आमां, पश्यामः। अस्तु, अरुणा भगिनी वदति वा, किम् अवगतम्? किं वदनीयं भगिनि? अस्य सूत्रस्य अर्थः कः? अत्र सूत्रम् अस्ति, अत्र खणे मनस् द्वयोः शब्दयोः श्रद्धा प्रतिघाते क्रियायोगे गतिसंज्ञा भवति। श्रद्धा प्रतिघातः नाम? प्रतिघातः नाम सम्पूर्णरूपेण इच्छापूर्तिः इति अर्थः, अथवा अभिलाषादिवृत्तिः इति अर्थः। अतः कणे शब्दः सप्तमी विभक्ते अस्ति, अतः निपातः संज्ञा, निपातः अभिलाषा अतिशये वर्तते। मनः कणे अपि अव्ययपदमस्ति, मनःशब्दः अपि अत्र अस्ति, परन्तु मनस् इति अव्ययं नास्ति इति अस्ति। समीचीनं भगिनि, सम्यक् अस्ति। तर्हि इदानीम् अत्र उदाहरणमेव पश्यामः। अग्रे भवती एव पठतु। आं भगिनि, प्रकृतसूत्रे श्रद्धा प्रतिघाते इति पदस्य कारणात् श्रद्धायाः प्रतिघातार्थे एव कणे तथा मनः इत्यनयोः क्रियायोगे गतिसंज्ञा भवति। अतः कणे हत्वा गतः तण्डुलस्य कणं विदार्य सः गतवान् इत्यर्थः। इत्यस्मिन् वाक्ये श्रद्धायाः प्रतिघातार्थः नास्ति इति कारणातः गतिसंज्ञा न भवति। प्रतिघातार्थ नास्ति इति कारणेन गतिसंज्ञा न भवति, अतः गतिसमासः अपि न भवति। ओके, अत्र विवरणं पठितवन्तः। कणे मनस् शब्दे श्रद्धा प्रतिघातः समासः गतिसंज्ञा भवति। अत्र विवरणमस्ति, श्रद्धा प्रतिघाते इत्यत्र श्रद्धायाः प्रतिघातार्थे इति स्वीकरणीयम्। अतः क्रियायोगे खण मनः शब्दयोः क्रियायोगे गतिसंज्ञा भवति। परन्तु इत्यस्मिन् तण्डुलस्य उदाहरणवाक्यमस्ति, तण्डुलस्य कणं विधार्य सः गतवान् इति अर्थः। खणे, अतः कणे हत्वा गतः। परन्तु उदाहरणं श्रद्धायाः प्रतिघातार्थे नास्ति इति कारणेन गतिसंज्ञा न भवति। गतिसंज्ञा न भवति इति कारणेन समासः अपि न भवति। मनः शब्दस्य उदाहरणमस्ति,
मनः हत्वा गतः अत्रापि मनसः प्रवृत्तिं निषिध्यः स गतवान् इत्यर्थः अत्र वाक्ये श्रद्धायाः प्रतिघातार्थः नास्ति कारणेन गतिसंज्ञा न भवति गतिसमासः अपि न भवति सरलमेव इत्युक्ते तीव्र इच्छायाः पूर्तिः इति अर्थः नास्ति चेत् गतिसंज्ञा न भवति गतिसमासः अपि न भवति तत्र स्वप्रत्ययस्य स्थाने ल्यबादेशः अपि न भवति अतः व्यस्तप्रयोगः एव हत्वा एव इति अस्ति हत्य इति नास्ति कणे हत्य इति नास्ति अस्तु समीचीनं तर्हि अग्रे उमा भगिनी अग्रे पठति वा उमा भगिनी अस्ति वा भगिनी हरि ओम् अस्तु शुभदा भगिनी पठतु अस्मि अहमस्मि अस्ति अस्तु पठतु मनः हत्वा मनोहत्य पयः पिबति न न कणे हत्वा कणे हत्वा कणे हत्य पयः पिबति तृप्तिपर्यन्तं पयः पिबति इत्यर्थः तृप्तिपर्यन्तम् ओके अतिशयेन अभिलक्ष्य संवृत्तिपर्यन्तं भगिनी उच्चैः पठतु न श्रूयते सारी अभिश्रूयते वा किञ्चित् उच्चैः एव वदतु ओके कणे हत्वा कणे हत्य पयः पिबति तृप्तिपर्यन्तं पयः पिबति इत्यर्थः अतिशयेन अभिलक्ष्य तन्निवृत्तिपर्यन्तं पिबति इत्यर्थः यथेच्छं पयः पिबति अभिलाष निवृत्ति यावत् पयः पिबति इत्यर्थः कणे योगः हत्वा इत्यस्मिन् कणे शब्दस्य हत्वा इति क्रियायोगे कणे मनसि प्रतिघाते 1466 इति सूत्रेण गतिसंज्ञा भवति तादृशस्य गतिसंज्ञकस्य गतिसंज्ञकस्य त्वा इति कृदन्तेन सह गतिसमासः सुगतिप्रायः कुगति प्रायः कुगति प्रायः इत्यनेन सूत्रेण भवति समासे कणे इति शब्दस्य विभक्तेः लुक् न भवति यतोहि अयं शब्दः निपातितः वर्तते समासे अनैपूर्व स्वयप् सूत्रेण स्वास्थाने लबादेशः भवति कणे हन् कणयोगः हन् योगः यप् अन्तर् हन् य वा यति इत्यनेन अनुदातो अन्तर् इति शब्दः तत्र न स्यात् कणे योगः हन्योगः लेप् कणे योगः हन्योगः य अन्तर् इति नास्ति तत् केवलं मुद्रा कापि पेस्ट् एरर् इत्यनेन अनुदातो
अनुदात्तो न अनुदात्त नास्ति स्क्रीन् रिफ्रेश् कृतं मया पश्यतु वाल्यपि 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 नाट् टु अनुदातु वाल्यपि इत्यनेन अनुदात्तोपदेशानाम् अनुनासिकान्तानाम् अङ्गानां मनतेः तनोत्यादीनां च लोपः भवति ल्यपि परतः केवलं मकारान्तानाम् अङ्गानाम् एव वैकल्पिकरूपं भवति न तु नकारान्तानाम् अङ्गानां हन् धातोः विषये तु एकमेव रूपम् हन् धातोः विषये एकमेव रूपम् अस्ति कणे योगः हा योगः या ह्रस्वस्य तिथि कृति तुक् इत्यनेन ह्रस्ववर्णस्य तुकागमः भवति तिक् संयुते तिक् प्रत्यये परे कणे योगः ह योगः तुक् योगः या कणे हत्य इति प्रातिपदिकं लभते स्वान्तं सुबन्तं स्वातो शुनकशुनः इत्यनेन सूत्रेण अव्ययसंज्ञकं भवति अतः तस्मात् स्वान्तात् सुबुत्पत्तिः यदा जायते तदा अव्ययाच्छुपः इत्यनेन सुप्रत्ययस्य लुक् भवति तर्हि कणे हत्य इति रूपं लभते प्रक्रिया तु समाना एव यथा पूर्वम् आसीत् वक्तुमिच्छति चेत् वदतु वदामि कणे हत्वा कणे हत्य पयः पिबति तृप्तिपर्यन्तं पिबति कणे हत्या कणे मनसि श्रद्धा प्रतिघाते इति सूत्रेण गतिसंज्ञा भवति गतिसमासः गतिसंज्ञा भवति गतिसमासः आगच्छति तादृशस्य गतिसंज्ञकस्य स्वा इति कृदन्तेन सह गतिसमासः कुगतिप्राव्ययः इत्यनेन सूत्रेण भवति समासे कणे इति शब्दस्य विभक्तेः लुक् न भवति यतोहि अयं शब्दः निपातितः वर्तते समासे अनै पूर्वे स्वा इति लबादेशः भवति इति सूत्रेण लबादेशः भवति कणे हन् यत् अन्तर्हन् सरि अन्तर्नीति नास्ति इति वदति वदति अन्तर्हन् योगः या वा यति इत्यनेन अनुदात्त उपदेशानाम् अनुनासिकान्तानाम् अङ्गानां तद् नास्ति इति मया उक्तं खलु तत्र वाल्यपि इति सूत्रं हा वदतु वाल्यपि इति सूत्रेण वाल्यपि इत्यनेन अनुदात्तोपदेशानां अङ्गानां वनते वनते तनोत्यादीनां च लोपो भवति लिपि प्रत्यये परतः लिपि प्रत्ययः अस्ति चेत्
अत्र लोपः भवति अनुनासिकान्तानाम् अङ्गानां वनते स्तनोत्यादीनां च लोपः भवति मनस् योगः हन् योगः य मनस् हन् य वागति किमर्थं मनस् इति वदति इदानीं कणे एव कणे इत्यस्य विषये वदन्ती अस्ति खलु मनस् इति किमर्थम् उक्तम् अत्र कणे योगः ह इदानीं वाल्यपि इति कार्यं जातं कणे योगः अयोगः य कणे ह य ह्रस्वस्य इति कृति सुक् इति तुगागमः भवति संयुते प्रत्यये परे कणे ह सुक् य कणे हत्य इति प्रातिपदिकं लभते स्वान्तं कृदन्तं स्वातो सुन् कसुनः इत्यनेन सूत्रेण अव्ययसंज्ञकं भवति अतः स्वान्तात् सुबुत्पत्ति यदा जायते तदा अव्ययादात्सुपः इत्यनेन सुप्रत्ययस्य लुक् भवति ओके सुप्रत्ययस्य लुक् मात्रम् लुक् भवति तर्हि कणे हत्य इति रूपं लभते समीचीनं सम्यक् अस्तु एवमेव अत्र प्रक्रिया अस्ति मनः हत्वा इत्यत्रापि एवमेव प्रक्रिया अन्ततो गत्वा तत्र हसि च इति सूत्रस्य कार्यं भवति तत्र किं शुभदा भगिनी एकवारं वदति वा तत्र किम् अस्ति इति आं भगिनि नमस्कारः तत्र मनः हत्वा इति मनोहत्य पयः पिबति इति भवति तृप्तिपर्यन्तं पयः पिबति इत्यर्थः मनः योगः हत्वा इत्यस्मिन् मनश्शब्दस्य हत्वा इति क्रियायोगे कणे मनसि श्रद्धा प्रतीघाते इति सूत्रेण गतिसंज्ञा भवति तादृशस्य गतिसंज्ञकस्य क्त्वा इति कृदन्तेन सह गतिसमासः कुगतिप्रादयः इत्यनेन सूत्रेण भवति समासे कणे इति शब्दस्य विभक्तेः लुक् न भवति यतोहि अयं शब्दः निपातितः वर्तते समासे अने पूर्वे क्त्वो ल्यप् इत्यनेन क्त्वा स्थाने ल्यबादेशः भवति मनस्योगः हन् योगः ल्यप् मनस्योगः हन् योगः य वा ल्यपि इत्यनेन लोपः भवति ल्यपि प्रत्यये परे केवलं मकारान्तानाम् अङ्गानाम् एव वैकल्पिकं रूपं भवति न तु नकारान्तानाम् अङ्गानां हन् धातोः विषये तु एकमेव रूपं मनस्योगः ह योगः य ह्रस्वस्य पितिकृति तुक् इत्यनेन ह्रस्वस्य तुगागमः भवति कृत्संज्ञके पित् प्रत्यये परे मनस् ह तुक् य मनस् इति पदस्य अन्ते सकारस्य स्थाने रु इति आदेशः भवति ससजुषोरुः इत्यनेन सूत्रेण मनर्योगः हत्य हसि च इत्यनेन हसि च परतः अतः उत्तरस्य रोः उकारादेशः भवति मन उ हत्य गुणसन्धिं कृत्वा मनोहत्य इति प्रातिपदिकं लभते क्त्वान्तं कृदन्तं क्त्वातो सुन्कसुनः इत्यनेन सूत्रेण अव्ययसंज्ञकं भवति अतः तस्मात् क्त्वान्तात् सुबुत्पत्तिः यदा जायते तदा अव्ययादात् सुपः इत्यनेन सुप्रत्ययस्य लुक् भवति तर्हि मनोहत्य इति रूपं लभते तर्हि अत्रापि यथा भगिन्या कणे इति शब्दस्य विषये उक्तं तत्र अत्र तु मनः इति स्वीकृत्य तदेव भवति केवलम् अत्र एकः एव भेदः इति किमिति चेत् तत्र मनोहत्य इति भवति हसि च इति सूत्रेण उकारादेशः तस्मात् अनन्तरं गुणादेशः इति सर्वं भूत्वा मनो इति भवति अत्र प्रथमतः वदामि वा भगिनी किं करणीयम् आं वदतु एकवारं हा तर्हि मनः हत्वा इति अस्ति तत्र मनः इति शब्दस्य
हत्वा इत्यस्य क्रियायोगे कणे मनसि श्रद्धा प्रतिघाते इति सूत्रेण गतिसंज्ञा भवति। तर्हि तादृशस्य गतिसंज्ञा भवति चेत् कृदन्तेन क्त्वा इति कृदन्तेन गतिसमासः कुगतिप्रादयः इत्यनेन सूत्रेण अपि भवति। तर्हि गतिसमासः अपि च प्रादिसमासः अपि भवति। समासे कणे इति शब्दस्य विभक्तेः लुक् न भवति, यतोहि अयं शब्दः समासस्य सप्तमेः प्रतिरूपः इति कृत्वा तत्र निपातितः इति अत्र दृश्यते। यद्यपि कणे इति अव्ययम् अस्ति, तत्र अव्ययादाप् इत्यनेन तस्य सुपः लुक् भवेत्, परन्तु अत्र तु निपातितः इति रूपेण तत् स्वीकृतं। तर्हि कणे इति निपातितः, निपातनम् अस्ति इति। अत्र पुनः क्त्वा इत्यस्य ल्यबादेशः अपि भवति। उपपदम् अस्ति इति कृत्वा, मनस् इति उपपदम् अस्ति इति कृत्वा इति मन्ये। तर्हि मनस् योगः हन् योगः ल्यप् भवति चेत् मनस् हन् य इति, तत्र हन् इत्यस्य नकारस्य वा ल्यपि इत्यनेन नित्यरूपेण लोपः भवति। अतः मनस् योगः ह योगः य, अत्र ह्रस्वस्य पितिकृति तुक् इति अस्ति। हकारोत्तरवर्ती अकारः ह्रस्वः अस्ति इति कृत्वा तत्र तुगागमः भवति। अतः मनस् ह तुक् य मनस् ह तुक् य इत्यत्र मनस् इति पदस्य पुनः ससजुषोरुः इत्यनेन रेफः भवति, मनर् इति भवति। मनर् योगः ह तुक् य इत्यस्य हत्य इति भवति। मनर् योगः हत्य। अत्र हशिच इत्यनेन हत्य इत्यस्य ह वर्णः इति हश् वर्णः अस्ति इत्यस्मात् मनर् इत्यस्य रेफस्य उकारादेशः भवति। अतः मन उ हत्य नकारोत्तरवर्ती अकार उकारयोः गुणसन्धिं भूत्वा मनो इति भवति। मनोहत्य इति भवति। तर्हि मनोहत्य इति इदानीं प्रातिपदिकम् अस्ति। अतः अस्ति, परन्तु क्त्वान्तं कृदन्तम् अस्ति। अतः क्त्वान्तो सुन्कसुनः। क्त्वान्तं नाम तत्र मूले तु क्त्वा प्रत्ययः आसीत्, तस्मात् अनन्तरं ल्यप् इति अस्माभिः तत्र क्तो समासे नैपूर्वे क्तो ल्यप् इत्यनेन ल्यबादेशः कृतः। अतः अत्र तु क्त्वान्तम् एव तत्र स्वीकृत्य क्त्वान्तो सुन्कसुनः ल्यबादेशे ल्यप् इत्यस्मिन् क्त्वा इत्यस्य अव्ययत्वं भवति क्त्वातो सुन्कसुनः इत्यनेन। अतः ल्यप् अत्र दृश्यते, परन्तु तस्यापि अव्ययसंज्ञकम् इति स्वीकारः भवेत्। तर्हि अतः क्त्वान्तम् अस्ति, तस्य प्रातिपदिकम् अस्ति इति कृत्वा तत्र सुबुत्पत्तिः जायते, परन्तु सुपः लुक् भवति अव्ययादाप् सुपः इत्यनेन। इति सर्वं कृत्वा मनोहत्य इति अन्तिमं रूपं लभते। आं महोदय, समीचीनं। धन्यवादः। नमस्कारः महोदय। नमस्कारः महोदय। समसन्धि अस्ति। इदानीं भगिन्या उक्तम् उपपदसमासः इति प्रादिसमासः इत्यपि भवितुमर्हति इति किमपि उक्तवती। तत्र प्रादिसमासः भवति वा? उपपदसमासः यदा भवति अत्र गतिसमासः एव, प्रादिसमासः नास्ति। तत्र मनःशब्दः उपपदरूपेण प्रयुक्तः अस्ति वा इति सा उक्तवती। इत्युक्ते तत्र उपपदसंज्ञा इति अस्मिन् अर्थे नास्ति। उपपदम् अस्ति, उपपदसंज्ञा नास्ति अत्र। प्रादिसमासः अपि न भवति खलु? प्रादिसमासः अपि न भवति, यतोहि अत्र धातोः योगः वर्तते खलु। योगः नास्ति। अस्तु, धातु साक्षात् अन्वयः अस्ति, धातु नास्ति। अवगतं, धन्यवादः। अस्तु,
महोदय भवान् एव पठितुमिच्छति वा पुरोव्ययम्? अहं प्रयत्नं करोमि भगिनि। अत्र मध्ये गन्तव्यं वा? न एतावता नास्ति। ओके ओके ओके। पुरोव्ययम् असिप्रत्ययान्तः पुरः शब्दः अव्ययं सः क्रियायोगे गतिसंज्ञः भवति। पुरस् इत्यव्ययं गतिसंज्ञकं स्यात्। निपातसंज्ञा वर्तते इति कारणेन स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा भवति। गतिसंज्ञा जायते इति कृत्वा अस्य कृदन्तेन सह गतिसमासः भवति कुगतिप्रादेः इत्यनेन सूत्रेण। अत्र गतिसमासः नित्यसमासः भवति, अपि च त्वा प्रत्ययस्य स्थाने लभादेशः भवति। पुरः प्रथमान्तम् अव्ययं प्रथमान्तम् उपसर्गाः क्रियायोगे तस्मात् सूत्र क्रियायोगे इत्यस्य अनुवृत्तिः। गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः। प्राग्रीश्वरान् निपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति। अनुवृत्तिसहितसूत्रं पुरः अव्ययं क्रियायोगे गतिः निपाताः। अस्तु, अत्र कश्चन शब्दः अस्ति पुरः इति शब्दः अव्ययम् अस्ति, असि प्रत्ययान्तम् अस्ति। कथं भवति इति न जानामि। प्रायः कथं भवति इति अग्रिमपरिच्छेदे दत्तमस्ति। तत्र पुरस् इति शब्दः सकारान्त अव्ययम्। सः क्रियायोगी गतिसंज्ञा भवति। इदानीं पुरशब्दः यत् अव्ययम् अस्ति, क्रियायोगे सः गतिसंज्ञः भवति। पुरस् इत्यव्ययं निपातसंज्ञा वर्तते। अस्तु, अत्र अग्रे कुगतिप्रादयः इति सूत्रेण तत्र गतिसमासः भवति। अनन्तरं क्रियायोगे उपसर्गः क्रियायोगे तस्मात् क्रियायोगे तस्य अनुवृत्ति भवति इति कृत्वा पुरुषशब्दस्य क्रियायोगे गतिसंज्ञा भवति। गतिश्च सूत्रात् अनुवृत्ति गतिसंज्ञा भवति। प्रागृहनिपाताः इति सूत्रात् निपातसंज्ञा अपि संज्ञा अपि अनुवृत्ता भवति। अनेन पुनः अव्ययं क्रियायोगे गतिः निपाताः इति अर्थः लभ्यते। पुरशब्दस्य गतिसंज्ञा भवति इति अर्थः क्रियायोगे। समीचीनं, तत्र किमपि नास्ति। पुरशब्दस्य गतिसंज्ञा क्रियायोगे। ओके, तर्हि अग्रे अपि पठतु महोदय। तत्र पुरशब्दस्य विवरणं। पूर्वाधर पूर्व अधर अवराणाम् असि पुरधवश्चैषाम्। अस्तु, अनेन सूत्रेण पूर्व अधर अवराणाम् असिः प्रत्ययः भवति अर्धातेः अर्थे। दिशा देशः तथा काल इत्येतेषु अर्थेषु इत्यर्थेषु तत्सन्नियोगेन तेषां यथासंख्यं पुरः अधः इत्येते आदेशाः भवन्ति। पूर्वम् अधर अवर इत्येते शब्दाः यदा दिशा स्थान काल इत्येतेषु अर्थेषु प्रयुज्यन्ते तदा तेषां सप्तम्यन्तेभ्यः पञ्चमन्तेभ्यः तथा प्रथमान्तेभ्यः रूपेभ्यः असि इति प्रत्ययः स्वार्थे विधीयते। तथा च प्रक्रियायां तेषां क्रमेण पुर् अध् अव् एते आदेशाः भवन्ति। अस्तु, पूर्वयोगः अस् इति स्थिते पूर्व अधर अवराणाम् असि पुरधवश्चैषाम् इति सूत्रेण पूर्वम् इत्यस्य स्थाने पुर इति आदेशः भवति। पुर्योगः अस् योगः पुर्योगः अस् पुरस् तस्य पुरः इति शब्दः निष्पन्नः भवति। अस्तु, अत्र
पुरा अधर अवराणाम् असि इति एकं सूत्रम् अस्ति असि पुरधवश्चैषाम् अस्तु अत्र पुर इति कालवाचि कालार्थे देशार्थे अथवा दिक्कार्थे यदि पुर् शब्दः अध् अध पुर् अध् किं पूर्वम् अधर अवर पूर्वम् अधर अवर इति शब्दाः काल अर्थे देशार्थे अथवा दिगर्थे प्रयुक्ताः भवन्ति चेत् तर्हि किं भवति तेषां क्रमशः पुर् अध् भगिनि न दृश्यते आमामाम् अहं पुनः तत्र डिस्कनेक्ट् जातम् एकं क्षणं महोदय स्क्रीन् शेरिङ्ग् आप्शन् एव न दृश्यते न जाने किमर्थम् अस्तु यस्य कस्यापि पुरतः अस्ति चेत् पठतु मम पुत्रः इदानीं नास्ति क्षम्यताम् एकक्षणम् आम् दृश्यते वा आं भगिनि दृश्यते इदानीं पूर्वम् अधर अवर इति शब्दानाम् इदानीं क्रमशः आदेशः भवति पुर् अध् अव इति पूर्व अधर अवराणाम् इति अस्ति तत् स्थानि भवति पुर् अध किम् अस्ति पुर् अध अव इति आदेशाः भवन्ति इति अस्ति उदाहरणार्थं पूर्वम् इत्यस्य इदानीं कस्मिन् अर्थे एतेषां प्रयोगः भवति चेत् तेषां सप्तमन्तेभ्यः पञ्चमन्तेभ्यः प्रथमान्तेभ्यः रूपेभ्यः असि इति भवति इदानीं पूर्वं शब्दस्य पूर्वस्मात् इति पञ्चमी रूपमस्ति तर्हि पूर्वस्मात् इत्यस्य अर्थे यदा पूर्वशब्दः प्रयुक्तः भवति तर्हि पूर्व अधर अवराणाम् असि पुर् अधवश्चेषाम् अवश्चयेषाम् इति सूत्रेण पुरादेशः भवति पुर्योगः तथा च तत्र अस् इति प्रत्ययः अपि भवति पुर्योगः अस् इति स्थिते पूर्वयोगः अस्ति इति स्थिते तत्र पूर्वशब्दस्य पुर् आदेशः भवति इदानीं पुरस् इति भवति तदनन्तरं सजशोरुः करवसनविसर्जनीयः इति सूत्रेण विसर्गादेशः भवति समीचीनम् इत्युक्ते पुरस् इति शब्दस्य अर्थः पूर्वस्मात् पूर्वः इति अर्थे आम् अत्र पूर्वस्मात् इत्यत्र पुरः इति अर्थः भवति एवं पुरः इत्युक्ते पूर्वस्मिन् इत्यस्मिन् अर्थे अपि भवति पूर्वस्मिन् इत्युक्ते पुरः अस्तु पूर्वस्मिन् काले इत्युक्ते पुरः काले इति भवति भगिनि पूर्वस्मिन् काले इत्युक्ते कालः इति शब्दस्य प्रयोगः एव नास्ति पूर्वं गतः इत्यस्मिन् अर्थे वा पूर्वशब्दस्य एव अर्थः अस्ति देशः दिक् कालः इति पूर्वस्यां दिशि इति वयं वदामः पूर्वः इत्युक्ते पूर्वदेशः इति अर्थः पूर्वः इत्युक्ते पूर्वस्मिन् काले ओके पूर्वदेशः
अतः पुरः इति शब्दस्य एते अर्थाः सन्ति। तादृशपुरशब्दस्य इदानीं गतिसंज्ञा क्रियायोगे। इति तत्र पुरस् इति अव्ययस्य गतिसंज्ञा इत्युक्ते अत्र पुरस् इति शब्दः कथं निष्पन्नः इति केवलं तत्र किञ्चित् उक्तम्। इदानीं तस्य आवश्यकता वस्तुतः नास्ति। पुरः इति अव्ययम् अस्ति, तस्य क्रियायोगे गतिसंज्ञा। अत्र पुरोव्ययम् इति सूत्रेण। तर्हि गतिसमासः कथं भवति इति पुरस्कृत्य इति वयं प्रयोगं कुर्मः खलु। पुरस्कृत्य इति शब्दस्य तत्र पुरस्कृत्य इति समस्तपदस्य प्रक्रिया अत्र प्रक्रिया दत्ता वर्तते। अनिमा भगिनी पठति वा? आं भगिनि। भगिनी किम् उक्तवती? पूर्वस्मात् पूर्वस्मिन् पूर्वः पूर्वः दिशः इति वा? पूर्वः इत्युक्ते पूर्वस्यां पूर्वादिक् पूर्वसन्ध्या प्रवर्तते इति अस्ति खलु। पूर्वादिक् पूर्वस्मिन् दिशि पूर्वस्यां दिशि देन् पूर्वस्मात् देशात् इति तादृशः प्रयोगः इति। पूर्वशब्देन एव तादृश अर्थः अस्ति। पूर्वशब्दस्य अर्थः देशः कालः दिक्। पूर्वस्यां दिशि इति वक्तव्यं चेत् पूर्वदिशि इति एव। पूर्वस्मात् देशात् इति वक्तव्यं चेत् पूर्वदेशात्। ओके, पूर्वादिक् इति। अस्तु अस्तु, अवगतं। त्रिषु अपि अर्थेषु भवति। इदानीं पुरस्कृत्य इति पुरस्कृत्य इति भवति। पुरस्कृत्वा इत्यस्मिन् पुरस् इति अव्ययस्य कृत्वा इति क्रियायोगे पुरोव्ययम् इति सूत्रेण गतिसंज्ञा भवति। तादृशस्य गतिसंज्ञकस्य त्वा इति कृदन्तेन सह गतिसमासः कुगतिप्रादयः इत्यनेन सूत्रेण भवति। समासे नन् पूर्वे त्वो ल्यप् इति सूत्रेण त्वा स्थाने ल्यबादेशः भवति। पुरस्योगः कृयोगः ल्यप् इति पुरस्योगः कृयोगः य भवति। ह्रस्वस्य पिति कृति तुक् इत्यनेन ह्रस्ववर्णस्य तुगागमः भवति। कृत् संज्ञके पित् प्रत्यये परे पुरस्योगः कृयोगः तुक् योगः य इति भवति। पुरस्योगः कृत्य पुरस् इति पदे ससजुषोरुः इत्यनेन पदान्ते सकारस्य स्थाने रु इति आदेशः भवति। पुरर्कृत्य खरवसानयोर्विसर्जनीयः इत्यनेन पदान्तरेफस्य स्थाने विसर्गादेशः खरि परे पुरः योगः कृत्य पोः पौच इत्यनेन कवर्गपवर्गयोः परतो विसर्जनीयस्य यथासङ्ख्यं जिह्वामूलीयः उपध्मानीयः च इत्येतावादेशौ भवतः चकारात् विसर्जनीयश्च, किन्तु तत्प्रबाध्य नम् स्फुरसोर्गत्योः इत्यनेन सूत्रेण नमस्फुरसोर्गत्योः अस्तु इत्यनेन सूत्रेण नमस्फुरस् इत्येतयोः गतिसंज्ञकयोः विसर्जनीयस्य सकारादेशो भवति। कुप्वो परतः पुरस्कृत्य इति प्रातिपदिकं लभते। त्वान्तं कृदन्तं त्वातोसन् कसुनः इत्यनेन सूत्रेण अव्ययसंज्ञकं भवति। अतः तस्मात् त्वान्तात् सुबुत्पत्तिः यदा जायते तदा अव्ययात् आचुपः इत्यनेन सुप्रत्ययस्य लुक् भवति। तर्हि पुरस्कृत्य इति रूपं लभते। अस्मात् सूत्रात् पुरो अव्ययम् इति सूत्रेण गतिसंज्ञा तु भवति। तदनन्तरं कृदन्तेन सह यदा योगः भवति तदा गतिसमासः भवति। कुगतिप्रादयः इत्यनेन सूत्रेण समासः भवति इत्यतः समासे नन् पूर्वे तो ल्यप् इति सूत्रं कार्यं करोति। अतः ल्यपादेशः भवति त्वा इति आदेशस्य स्थाने। इदानीं कृ इति ह्रस्वः अस्ति, अतः
ह्रस्वस्य पिति कृति तुक् इति भवति, अतः कृत्य इति रूपं वयं प्राप्नुमः। इदानीं पुरस्य शब्दः सकारान्तः अस्ति, तस्य ससजुषोरुः इत्यनेन रेफादेशः भवति। तदनन्तरं खरवसानयोर्विसर्जनीयः इत्यनेन तस्य विसर्गादेशः भवति। इदानीं कुप्वोः इत्युक्ते तदनन्तरं पुरः इति विसर्गस्य अनन्तरं क वर्णः अस्ति, कृ इति, अतः कुप्वोः कपौच इत्यनेन कवर्गः परः अस्ति इत्यनेन जिह्वामूलीयः आदेशः भवति। परन्तु तत् प्रबाद्य अन्यं सूत्रं भवति नमस्पुरसोः गत्योः। यदा गति सज्ञकं भवति तदा नमस् अपि च पुरस् शब्दस्य सकारादेशः भवति, अतः विसर्गस्य स्थाने पुनः सकारादेशः एव भवति, पुरस्कृत्य इति रूपं भवति। इदानीं त्वान्तं कृदन्तमस्ति, अतः त्वाक्तोसुन् कसुनः इत्यनेन सूत्रेण अव्ययसंज्ञं भवति, संज्ञा भवति। अव्ययसंज्ञा अस्ति, अतः अव्ययदासुपः इत्यनेन सुप्रत्ययस्य लुक् भवति, पुरस्कृत्य इति रूपम्। पुरस्कृत्य इति शब्दस्य अर्थः कः? अन्यं ऐ मीन् कमपि किं लैक् ब्रह्मं पुरस्कृत्य अग्निं पुरस्कृत्य गच्छति इति तादृशं वदन्ति किल। कोऽपि भवति सः एव पुरतः भवति, अन्ये तस्य तम् अनुगमन्ति इति। अस्माकं पुरतः अस्ति इति अर्थः, अथवा तस्मिन् विषये, तत् पुरस्कृत्य मीन्स् तस्मिन् विषये। ओ, विषयमपि अस्तु, अबौट् सम्थिङ्ग्। अङ्गीकृत्यमिति अस्ति वा? अङ्गीकृत्य इति अपि अर्थः वा? अङ्गीकृत्य इति अङ्गीकारः प्रायः तस्य पुरस्कारः भवति, अङ्गीकारः भवति इति। पुरस्कृत्य इत्युक्ते अवार्ड् इत्यस्मिन् अर्थे अपि भवितुमर्हति खलु? हा, तत्तु इत्युक्ते सम्मानं कृत्वा, पुरस्कारं कृत्वा। पुरतः इति अर्थः प्राधान्येन भवति। अङ्गीकारः इति अर्थः मया न दृश्यते, परन्तु अस्ति वा इति द्रष्टव्यम्। on account of having placed in front of, concerning, about इति अर्थः। मराठी भाषायां, हिंदी भाषायां तु अस्ति पुरस्कारः, पुरस्कार करते हैं, सो पुरस्कारः एव भवति किल, पुरस्कृत्य इति न भवति। हा, पुरस्कृत्य इति न भवेत्, पुरस्कारः। पुरस्कारः इत्युक्ते तत्र अवार्ड्। पुरस्कार इति नौन् इति अस्ति, तर्हि अवार्ड् इति। तत्रापि अङ्गीकारः इति अर्थः नास्ति खलु? हा, तत्र नास्ति, अवार्ड् इत्यर्थे तु नास्ति, परन्तु अन्ये अर्थे, अन्यस्मिन् अर्थे द्रष्टव्यं, दृष्टवती। हा, अस्तु अस्तु अस्तु, समीचीनम्। अत्र इम्पार्टेन्स् इति अर्थे भवति पुरस्कृत्य। किम्? गिविङ्ग् इम्पार्टेन्स् टु सम्थिङ्ग् इत्यस्मिन् अर्थे भवति वा? इम्पार्टेन्स् इत्युक्ते पुरतः स्थाप्य कुर्मः चेत् इम्पार्टेन्स् अपि भवितुम् अर्हति। पुरस्कृत्य चिन्तनं भवति इति इत्युक्ते बहवः विषयाः सन्ति, एतमेव विषयं स्वीकृत्य वयं पश्यामः इति कृत्वा इम्पार्टेन्स् दत्त्वा प्रयोरिटैसिङ्ग् इति अर्थः अपि भवितुमर्हति। आङ्ग्लभाषायाम् अनुवादः क्लेशाय भवति। प्रयोरिटैसिङ्ग् इति अपि भवति। We get just a sense, that is all we can talk. या समीचीनम्। अस्तु, अत्र स्थगनं कुर्मः। नमस्कारः, धन्यवादः।